अथ द्वाविंशः सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसेश्वरः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा सान्त्वयिता वश्यस्त्रीणां तथा तथा यथा यथा प्रियं वक्ता परिभूतस्तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः द्रवतो मार्गमासाद्य हयानिव सुसारथिः वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान्न त्वां घातयामि वराणने वधार्हामवमानार्हां मिथ्या प्रव्रजने रताम् परुषाणि हि वाक्यानि यानि यानि ब्रवीषि माम् तेषु तेषु वधो युक्तस्तव मैथिलिदारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितव्यौ मे यौवधिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनी द्वाभ्यामूर्ध्वं तु मासाभ्यां भर्तारं मामनिच्छति मम त्वां प्रातराशार्थे सूदाश्छेत्स्यन्ति खण्डशः तां भर्त्स्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ताविषे दुर्विकृते क्षणाः ओष्ठप्रकारैरपरा नेत्रैर्वक्त्रैस्तथा पराः सीतामाश्वासयामासुस्तर्जितां तेन रक्षसा ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तशौटीर्यगर्वितं नूनं न ते जनः कश्चिदस्मिन्निःश्रेयसि स्थितः निवारयति यो न त्वां कर्मणोऽस्माद्विगर्हितात् मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापिकः राक्षसाधमरामस्य भार्याममित तेजसः उक्तवानस यत्पापं क्वकतस्तस्य मोक्ष्यसे यथा दृप्तश्च मातङ्गः शशश्च सहितौ वने तथा द्विरदभद्रामस्त्वं नीचशशवत्स्मृतः सत्त्वमिक्ष्वाकुनाथं वै क्षिपन्निहन लज्जसे चक्षुषो विषये तस्य नयावदुपगच्छसि इमे ते नयने क्रूरे विकृते कृष्णपिङ्गले क्षितौ न पतिते कस्मान्मामनार्य निरीक्षतः तस्य धर्मात्मनः पत्नी स्नुषा दशरथस्य च कथं व्याहरतो मां तेन जिह्वा पापशीर्यति असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वां कुर्म्यदशग्रीव भस्मभस्मार्हतेजसा नापहर्तुमहं शक्या तस्य रामस्य धीमतः विधिस्तव वधार्थाय विहितो नात्र संशयः शूरेण धनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माच्चिद्दारचौर्यं त्वया कृतं सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षता नीलजीमूतसङ्काशो महाभुजशिरोधरः सिंहसत्त्वगतिश्रीमान् दीप्तजिह्वोग्रलोचनः चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनेनद्धो भुजङ्गेनेव मन्दरः ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः
उवाच रावणः सीताम् भुजङ्ग इव निःश्वसन् अनयेनापि सम्पन्नमर्थहीनमनुव्रते नाशयाम्यहमद्य त्वाम् सूर्यः सन्ध्यामिव ओजसा इत्युक्त्वा मैथिलीम् राजा रावणः शत्रुरावणः सन्ददर्श ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणाम् तथा गोकर्णीम् हस्तिकर्णीम् च लम्बकर्णीमकर्णिकाम् हस्तिपद्यश्वपद्यौ च गोपदीम् पादचूलिकाम् एकाक्षीमेकपादीम् च पृथुपादीमपादिकाम् अतिमात्रशिरोग्रीवामतिमात्रकुचोदरीम् अतिमात्रास्य नेत्राम् च दीर्घजिह्वानखामपि अनासिकाम् सिंहमुखीम् गोमुखीम् सूकरीमुखीम् यथा मद्वशगा सीता क्षिप्रम् भवति जानकी तथा कुरुत राक्षस्यः सर्वाः क्षिप्रम् समेत्य वा प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीम् दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीम् प्रतिगर्जत उपगम्य ततः क्षिप्रम् राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवमिदम् वचनमब्रवीत् मया क्रीडमहाराज सीतया किम् तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वरा नूनमस्याम् महाराज न देवा भोगसत्तमान् विदधत्यमरश्रेष्ठास्तव बाहुबलार्जितान् अकामाम् कामयानस्य शरीरमुपतप्यते इच्छतीम् कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्या समुत्क्षिप्तस्ततो बली प्रहसन्मेघसङ्काशो राक्षसः सन्न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनी ज्वलद्भास्करसङ्काशम् प्रविवेश निवेशनम् देवगन्धर्वकन्याश्च नागकन्याश्च तास्ततः परिवार्य दशग्रीवम् प्रविशुस्ता गृहोत्तमम् स मैथिलीम् धर्मपरामवस्थिताम् प्रवेपमानाम् परिभर्त्स्य रावणः विहाय सीताम् मदनेन मोहितः स्वमेव वेश्म प्रविवेश रावणः इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्वाविंशः सर्गः।